देवादयवीरयत्वम् आहास्महि प्रदयामातनोभिर्मानधामभ्यते सोमराजन् अग्निर्मन्यं प्रतिददन् पुरस्तादब्धो गोपाः परिपाहिनस्तो प्रत्यञ्चो यन्त्रनिगतः पुनस्ते मयिषां चित्तं प्रविधाविने सदा धाताधातॄणां भुवनस्य यस्पतिर्देवं सवितारमयुमाक्षाः इमं यज्ञमश्विनो भापुरस्पतिर्देवाः पां तेजमान्यर्धात् परविधानो वैरश्चर्मयगं तदस्मिन् हवे प्रबोधः पुरुषो तनः प्रजाये हर्यश्रवणयेन्द्रमानो रीरिषोमापराधाः येन समज्ञापदेवमन्दिन्द्राग्निभ्यामवगादामहेतान् तसवो रुद्रादित्यावनिस्पृशं महाग्रन्थेत्रावतिराजमक्रन् अर्वाञ्चमिन्द्रमुदोहवामहे योगो चित्तनजगस्पतिज्ञः इमन्नो यज्ञं यवेजश्वास्य कर्म हरिगोमेति नन्त्वा ॐ देवीं वाचमजनेन्द्रदेवास्तां विश्वरूपाः पशवो वदन्ति तानो वन्द्रेषमर्जन्तुहानादे कर्वागस्मानुपतिष्ठतयतो अयं मुहूर्तः शुभमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु ॐ शुक्लाम्बरधरं विष्णुं श्रीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव रत्नं सुदिनं तदेवाताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्ग्रेयं स्मरामि यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीहृदयो भूतध्रुवाणि धर्मधर्मः स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषस्तमय नित्यं भजामि शरणं हरिव सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयो भगवान् मङ्गलाय तनो हरे लाभस्तेषां जयस्तेषां गुरुस्तेषां पराभवः येषामिन्दे परश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यः श्रीलक्ष्मीनारायणाभ्यां नमः श्री सीतारामाभ्यां नमः श्री भूनीलासमेत श्री प्रसन्न वेंकटेश्वर स्वामिने नमः श्री मदनंदगढ़ विश्वक्सेनादि भक्त परिवारेभ्यो नमः श्री आदिलक्ष्मी चंद्रलक्ष्मी समेत श्री वेंकटलक्ष्मी नृसिंह स्वामिने नमः श्री रुक्मिणी सत्यभामासमेत श्री कृष्ण ब्रह्मणे नमो नमः श्री मदनंदगढ़ विश्वक्सेनादि भक्त परिवारेभ्यो नमः पूर्वाचार्येभ्यो नमः सहस्राचार्येभ्यो श्री वैष्णवेभ्यो महाभागवतेभ्यो नमो नमः दर्भे स्वाकेन दर्भान् धारयमानः मैत्रवाणि प्राणानायन्या ॐ भूः వచ్చిన తర్వాత చేయండి ప్రస్థానం చేసుకోండి వచ్చిన తర్వాత చేయించుకోవచ్చు యజమానः సౌజ ప్రక్షాళ్య చేయగలుగునేసి आचम्या ओम अच्युताय नमः तागेसे ओम अनंताय नमः ओम गोविंदाय नमः पुनः हस्तौ च प्रक्षाल्य आचम्या हस्तौ च प्रक्षाल्य ओम अच्युताय नमः ओम अनंताय नमः ओम गोविंदाय नमः पुनः हस्तौ च प्रक्षाल्य यजमानस्य हस्तौ च प्रक्षाल्य ओम अच्युताय नमः ओम अनंताय नमः ओम गोविंदाय नमः पुनः हस्तौ च प्रक्षाल्य ओम प्रतिष्ठन्दोपविश्वासायते भूमिपालकायते श्यामिरोदे नाम ब्रह्माकर्मतमारभेत् ओम श्री गोविंद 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 श्री महाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरात्रे श्री श्वेतवराहदेवैवस्पतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे कृताब्दे मेरोपदक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णाकावेर्योर्मध्ये देशो वनस्थले भगवता भगवत्सन्निधौ
तन्निरोऽस्मिन् प्रोक्तमानस्य व्याहारगजान्द्रमाणेन प्रभवादिशेवत्सराणां मध्ये श्रीमङ्गलकरक्रोधिनाम संवत्सरे दक्षिणायने वर्षऋतुश्रावणमासे शुक्लपक्षे इन्दुवासयुक्तायां चतुर्दश्यां शुभैतो वासरस्तु इन्दुवासयुक्तायां नक्षत्रे श्रवणा नक्षत्रयुक्तायां शुभयोगशुभकर्णयं निष्ठायास्यां शुभैतो अस्य यजमानस्य गोत्रोद्भवस्य कामिल गोत्रोद्भवस्य यजमानस्य विनयरेड्डी नामधेयस्य धर्मपत्न्याः धनलक्ष्मी नाम्याः राजशेखर नामधेयस्य माधवी नाम्याः लक्ष्मी नाम्याः सह कुटुम्बानां पालवल्ली गोत्रोद्भवस्य यजमानस्य सुब्रह्मण्यं नामधेयस्य धर्मपत्न्याः रमणम्मा नाम्याः श्रीनिवासो नामधेयस्य माधवी नाम्याः శ్రీజస్విక నామ్యాః సహ కుటుంబ అమ్మ అందరూ కూడా మీ యొక్క గోత్రనామాలను మనసులో తలుచుకోండి ఒకసారి. అందరూ చెప్పింది పలకండి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ఆధ్యాత్మిక ఆదిదైవిక ఆదిభౌతిక తాపత్రయ నివారణ అర్థం మనో అభిలషిత కామన సిద్ధ్యర్థం సమస్త మంగళ వాక్యర్థం బ్రహ్మాది సకల ముని జన సంసేవితస్య మమ గృహే నిత్య ధనలక్ష్మి ధాన్యలక్ష్మి సహిత అష్టలక్ష్మి నివాస సిద్ధ్యర్థం శ్రీ వెంకటేశ్వర స్వామినః తిరుకల్యాణ మహోత్సవ తత్వేన అద్య విశేషతః తిరుకల్యాణ మహోత్సవ తత్వేన శ్రీ పాంచరాత్ర దివ్యాగమ ప్రోక్త ప్రకారేణ సంభావిత నియమేన సంభావిత ద్రవ్యేణ యథా జ్ఞానతః కరిష్యమానః తదాదౌ కుండ మండప యాగోప కరణాది సమస్త ద్రవ్య శుద్ధ్యర్థం ఆత్మనః శుద్ధ్యర్థం శ్రీ వైష్ణవై మహాజనై సహ వాసుదేవ పుణ్యాహవాచనం కరిష్యే తదాదౌ అస్య తిరుకల్యాణ కర్మణః నిర్విఘ్నత సిద్ధ్యర్థం శ్రీ విశ్వక్సేనారాధన కరిష్యే తదాదౌ పాత్ర సాధనంచ కరిష్యే. మీ యొక్క కోరికలు ఏమున్నా కూడా మనసులో స్మరించుకొని ఆ యొక్క భగవంతుని ప్రార్థించుకోండి. ओम श्रीं श्यार्के रूपिणी अभयदर्गे परिकल्पयामि ओम गंगायै पितृव्याकरायै पाद्यरूपिणी हाराज परिकल्पयामि ओम सरस्वती आत्मनियात्मी महाजन्ये परिकल्पयामि ओम वर्णा इष्टानि यात्मी हाष्टानि परिकल्पयामि ओम शान्ति शुद्धोदकरूपिणी शुद्धोदक परिकल्पयामि प्रत्येकः पात्रं दुष्यवर्जं दिभागच्छावर्जं निध्यात्वावो नमो नारायण सत्रवाराय मन्त्रया ओम ब्रह्मशास्त्रारम्भद्रव्यानुसात्मानुसगोच्चेन प्रोक्षयेत्
ओम अपवित्र पवित्रो वा सर्वावस्थांगतो विवाह स्मरेत् पुंडरीकाक्षं समाख्याभ्यन्तरश्रुतिः ओम पुंडरीकाक्षाय नमः ओम धूम गणपाय नमः ओम धूम धूमोग्राय नमो नमः ओम धूम जगज्योतिरूपाय नमो नमः श्रीमान सूत्रवदेनाथ गजाश्वगदेविदाभन्नवदन शांत प्रभाकर समप्रभा नेत्रपाणि विजयकेश्वर विश्वरक्षापरायण भक्तान्तराय विद्वंसे आर्यामात्याकृपानिधे विश्वक्सेनं चतुर्बाहो वेङ्कटक्रगदाधरो आसीनन्तर्जने हस्तं विश्वक्सेनं नमाश्रये ओम श्रीमते नान्यवे परितो वदन्ति तविश्वक्सेनाम्नैर्देयोऽस्मान् वेष्टेन च वयं विष्मः तविश्वक्सेनामुषिदाहवे ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नः शान्तः प्रचोदयात् ध्यायामि ध्यानं समर्पयामि विश्वक्सेना सकलविपदप्रौढसेन्याधिनाथो मुद्राचक्रे करतलयुगे सिंहदण्डौ ददानो मेघश्यामं सुमणिमकुटं वेदवस्त्रं शुभाङ्गो ध्यायेद्देवं दनुजदलितं सूत्रवत्या समेतो ओम सूत्रवती रमेश विश्वक्सेनाय नमः ध्यायामि ध्यानमर्पयामि आवाहयामि सुवरत्नकैर्यं मध्यासनं समर्पयामि हस्तारविन्दयोः अर्घ्यं समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि वामावप्रणन्तप्रथमे प्रथमे भूतापनात्मा पुनन्तरब्रह्मणस्पदब्रह्मभूतापनात्मा हतस्नापयामि ओमापोहिष्ठामयवस्तानभोजेतरातना महेरणाय रक्षसे योगशिवतमोषस्तस्य भालयते हनः यदेव मातरः तस्मारण्यमामोयस्य क्षयाय जिमथा आपो जनयथा जनः ओम हृदयाय नमः हृदये स्वाहा शिखाय वशकवचाय वं नेत्राभ्यामोषध हस्तराय वटो किरीटकुण्डलावनमाला श्रीवत्सा कौस्तुभचक्रशङ्खपद्मगदा पादाम्बुजगणमुद्रां च प्रदर्श्यामत्येकतः विश्वक्सेनमुद्रां च प्रदर्शयामि अदवस्त्रयुक्तं समर्पयामि उत्तरीयं समर्पयामि ऊर्ध्वमुद्रां समर्पयामि यज्ञोपवीतं समर्पयामि ओम यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत्सहजं प्रस्तात् आयुष्यमग्निं वदनं शुभ्रं यज्ञोपवीतं परमस्तु तेजः अतपरिमलगन्धान्तारयामि ओम गन्धद्वारान्तरादर्शान् नित्यमष्टां करेषणे ईश्वरेकं सर्वभूतानां तामिमपह्मये श्रियो हरिद्राचूर्णं समर्पयामि ओम हिरण्यवर्णां हरिणीं वर्णनयदस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः कुङ्कुमादिगणद्रव्यान् समर्पयामि ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् अथ पुष्पैः पूजयामि ओम विश्वक्सेनाय नमः ओम भोक्तवत्या समेताय नमः ओम धेनेशाय नमः ओम धर्ममालकाय नमः ओम शोभनांगाय नमः ओम मणिकुण्डलधराय नमः ओम हरिवक्त्राय नमः ओम श्रीमते विश्वक्सेनाय नमः ओम हरिप्रियाय नमः ओम सर्वशास्त्रार्थतत्त्वज्ञाय नमः ओम सर्वाभीष्टफलप्रदाय नमः सपरिवाराय सुदति समेतस्य विश्वक्सेनाय नमः नानाविधपरिवारपुष्पाक्षतान् समर्पयामि अतः सुमनसः धूपमाग्रापयामि साक्षात् प्रत्यक्ष दीपं संदर्शयामि ओम बुद्धिर्यस्वजातवेदपक्षनिरतिं मम अयोगश्चमश्चमावहादेवनं च दिशो दशाः दुःखदीपानां समर्पयामि ओम पञ्चपृथिवी भूतावनात्मा अनन्तरब्रह्मणस्पतिर्ब्रह्मभूतावनात्मा मतनैवेद्यं
प्रोक्ष्य परिशिष्य शोषणदाहन प्लावनानि कृत्वा सुरभिमन्त्र्यामृतीकृत्य आन्द्रासमन्त्र्या निवेद्य ओम प्रोक्ष्य परिशिष्य शोषणदाहन प्लावनानि कृत्वा सुरभिमन्त्र्यामृतीकृत्य आन्द्रासमन्त्र्या निवेद्य देवस्य त्वाविदपृतवे अश्विनार्बाहुभ्यां गोष्णास्ताभ्यां प्रतिगृह्णातों देवस्य त्वाविदपृतवे अश्विनार्बाहुभ्यां गोष्णास्ताभ्यां प्रतिगृह्णात्प्रावणोर्पयामि हस्तप्रक्षालयामि पादप्रक्षालयामि मुखे श्रद्धा आचमनीयो समर्पयामि वाङ्मणिपदानि क्रमेष्टर्गोपादाभ्यः तदा धर्मान् जायेन तां पुनर्दर्पयामि भोगे बलिष्ठकर्पूरे नागवल्लीतले रथो मुक्ता चोरणमायुक्तो ताम्बूलं देवभ्यदां ताम्बूलं त्र्यण्डो राजमणीयो समर्पयामि ओम् अथ नीराजनं दर्शयामि ओम नमो हेगुंदे जाते रोगानश्चम्बरजगत आभि प्रदक्षिणागमिष्या महापरिपादया ओम तत्पुरुषाय विद्महे वेत्रहस्ताय धीमहि तन्नश्चान्त प्रचोदयात् आनन्दमङ्गलकर्पूरनीराजनं दर्शयामि नमस्करोमि जय भोलो विश्वक्सेन भगवान् की अनया ज्ञानावाहन षोडशोपचारपूजां समर्पयामि चन्द्रमाच्चादयामि धामनाभ्यां मीलयामि रक्तंदर्शयामि गीतंश्रावयामि आन्दोलनारोहयामि स्मरणारोहयामि गिदानारोहयामि समस्त राजोपचारभक्त्योपचक्त्योपचार मानसोपचार षोडशोपचारपूजां समर्पयामि विश्वक्सेन प्रसन्नो वरदो भवतु उत्तरे भवकर्मण्यविघ्नमस्तु विश्वक्सेन हायदास्थानप्रतिष्ठापयामि इत्युद्वासयेत् ॐ यज्ञेन यज्ञमयेन्द्रदेवाः तानि धर्माणि प्रथमान्यासन् तेनागं महिमाः स्वयन्ते यत्र पूर्वे राज्याः सन्ति देवाः विश्वक्सेन प्रसादः जगता गृह्णामि अर्धकस्यामयं शिरसि धारयेत् यजमानस्य यथा गृह्णन्तु ॐ शतमानं भवति शतायः पुरुषः शतेन्द्रिय आयुष्देवेन्द्रिये प्रतिष्ठते आचार्याः प्राणायाम्या पूर्वात्मेवन्विषे निष्ठायामस्यां श्वेदोऽसेदर्कल्यामः स्वाङ्गत्वेन विश्वक्सेनारानन्तरेण वासुदेवम्याः वाचनं करिष्ये भगवतादेन भगवता वीर्येण भगवतस्तेषां भगवतः कर्मणा भगवतः कर्म करिष्यामि ॐ शरणं पवित्रमिदमन्त्रेण भूमिं प्रक्षालयावां शरणं पवित्रमिदतः पुराणं येन बोधस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूतादिपाप्मानमराजिन्दरेम विष्णोराजपवित्रेण तपै सम्मार्जयेम विष्णोराजविष्णः पुत्रविष्णः शत्रयेत्वा विष्णः स्योर्विष्णः द्रवजविष्णवद्विष्णवेत्वा देवस्य तिमन्त्रेण भूमो अक्षतान्विकीर्यावहं देवस्य त्वाभितप्रथमे अश्विनोर्बाहुभ्यां गोष्णास्ताभ्यां प्रतिगृह्णात् गन्धद्वारेन्द्रेण गौमयेनावृत्यावम् गन्धद्वारान्दुरादृशां नित्यष्टां करेषिणे ईश्वरेकं सर्वभूतानां दामि समर्पयेत्य धनुर्धराय मन्त्रेण भूमिं सम्प्राप्य ॐ धनुर्धराय विद्महे सर्वसिद्ध्यैः धीमहि तन्नो धरा प्रचोदयात् आवन्दन्ति पञ्चशूर्णीरं कृत्य ॐ आवन्दन्तु जीवसे दीर्घायत्वाय वर्तते यस्माहुदाकीर्णामन्यमानामत्यमप्यजोहवीमि देवस्य तिमन्त्रेण भूमस्तान्विकीर्य ॐ देवस्य त्वार्गप्रथमे अश्विनार्बाहुभ्यां गोष्ठास्ताभ्यां प्रतिगृह्णात् युवासुवासामिति वस्त्रं निधाय ॐ युवासुवासा परिवेदागात्तौष्टेयान् भवति जायमानः तद्वीरालक्कवै उन्नयन्ति स्मादिव मनसा देवयन्तः ग्रीष्म हेमन्तेन धान्यपीठं परिकल्प्य ओम ग्रीष्म हेमन्त उदरवन्दश्च आश्रितन्नो अस्तु तेषामतो नागं सदशावदानां निवातयेषां वयस्याम ग्रीष्म हेमन्तेन धान्यपीठं परिकल्प्य ओम शन्नो देवीर्वत्रेण शतवत्रवन्दं विलिख्य ओम शन्नो देवीर्विष्टाय आवहन्तवेदये शय्या विष्टावन्तुनः धन्वा नागेन्द्रेण प्रावक्रान्तर्माणास्तेर्या ओम धन्वा नागाधन्वानाजञ्जाय धन्वा नादेव समदो देव धनशत्रो रपकामुग्नो धन्वाना सर्वा विशोदयेम आकलशे श्रुतिसूत्रवेष्टितं लक्षणं भगलकं निक्षिप्य ओम आकलशे
हिरयज्ञेषु वर्धते चिन्नो देवी गन्धोदकं पूरयित्वा ॐ चिन्नो देवी विष्टायामो भवन्तवेदये शय्यो विश्रावन्तु नः आपो वा इत्यभिमन्त्र्य ॐ आपो वा इदगन्धर्व विश्वाभूतान्य प्राणावाम तदाभो अन्नवाम सम्राडाव विरालाव प्राणाव चन्दागुष्यापो यो देवस्यापो इदगुष्यापो सत्यनावर्तनादेवता देवस्यद्वेदमन्त्रेण ऊर्ध्वाग्रं कोशं निक्षिप्य ॐ देवस्यत्पार्वतपृष्ठे अस्मार्बाहुभ्यां पोष्णास्ताभ्यां परिगृह्णातु प्रभो यज्ञेषु सुदवल्लवा निक्षिप्य ॐ प्रभो यज्ञेषु देवयन्तो अर्चिन्द्यावा नमो विपृथिवी सत्ये येषां ब्रह्माणि सामानि विप्राविष्टक्वेन्द्रमणिनां शाखाः या प्रणीतिमन्त्रेण नारिकेलफलं निक्षिप्य ॐ याः फलनेर्याफलाष्पाया श्रुष्णेः राष्ट्रमणरेकाणमन्त्रेश्चक्राय मे तस्मिन् ॐ प्रमदामावर्धिता मदनग्रहकाम्यया मुद्यतावतार इहाभिमता मन्दसिद्धिता मन्दशरीरो नमो नमः भगवान् सुदर्शनागच्छ इत्यावाह्या श्री विजयपल्ली नायकालमेत श्री महासुदर्शनाय नमो नमः ध्यायामि ध्यानं समर्पयामि नामः स्वागत प्रतिमा सन्निधानमुद्रां च प्रदर्शय हृदयाय नमः शिरसे स्वाहा हिताय वज्रकवचाय नेत्राभ्यामवद हस्तराय पट किरीट कुण्डल वनमाला श्रीवत्स कौस्तुभ चक्र शङ्ख पद्म गदा पादाग्रेयमन्त्रां च प्रदर्श्य विशेषतः कलशप्रचक्रमन्त्रां विन्यस्य ध्यायामि ध्यानं समर्पयामि चक्रो शङ्खो ददामं वर्षमधिविशोषोलपाशाङ्कुशास्त्रो बिभ्राणो वज्रकेटे हलमसलकदा कुन्दमध्यक्रदंष्टो ज्वालाकेशोदृणेत्रो ज्वरतलमहारकेयोरपोषो ध्याये चत्कोणतं समसकलविभजनप्राणसंहारचक्रो ध्यायामि ध्यानं समर्पयामि आवाहयामि सुवर्णकैदेहं सिंहासनं समर्पयामि हस्तयोः वाद्यं समर्पयामि वादारुणयोः वाद्यं समर्पयामि मुखे मुखासमणयो समर्पयामि अस्नामयामि वाम् अपवित्र पवित्र वा सर्वावस्थांगत विवाह स्मरे पुनरेकाक्ष समाक्ष्याभ्यन्तरशुचिभे स्नानानन्तरं शुद्ध आचमनीयो समर्पयामि वामपणन्तपदवे पदवे बोधापणातु माम् अनन्तरब्रह्मणस्पदे ब्रह्मभूतापणातु माम् श्री विजयवल्ली नायकालमेत श्री महासुदर्शनाय नमो नमः अथवस्त्रयुग्मो समर्पयामि वामिवासवासा परिवेदागात्सश्रेयान् भोजयायमानः सन्धीरा सक्कवै उन्नयन्ति स्वादेव मनसा देवयन्तः उत्तरय समर्पयामि ऊर्ध्ववृन्दाः समर्पयामि यज्ञोपवेदं समर्पयामि दिव्यश्री चन्दनो समर्पयामि ओम गन्धद्वारान्धरादर्शां नित्यविष्टाकरेषणे ईश्वरेकं सर्वभूतानां तामेवावह्वये श्रेयो हरिद्राजोषं समर्पयामि कुङ्कुमादिद्रव्यान् समर्पयामि ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् अथ पुष्पैः पूजयामि वामचक्राय नमः ॐ चक्राय नमः ॐ चक्राय नमः ॐ सूर्यचक्राय नमः ॐ ज्वालाचक्राय नमः ॐ श्री महासुदर्शनाय नमः ॐ सहस्रबाहवे नमः ॐ षट्कोणान्तरमूर्तये नमः ॐ सहस्रबाहवे नमः ॐ सहस्राक्षाय नमः ॐ श्री महासुदर्शनचक्राय नमो नमः नानाविधपरिमल पत्रपुष्पाक्षरान् समर्पयामि सुमधाधूमाग्रापयामि ओम ध्यानं विवादं प्रयामि स्वानमताय नामज्ञो कविगुणं राजवैजनानामानन्दनाभागमेन्द्रदेवाः साक्षात् प्रत्यक्षदैवं सन्दर्शयामि बुद्धेः पुष्पजातवेदवग्निर्वृतिं मम मशोगश्च मह्यमावह देवनञ्चादिशो दशाः धूपदीपानान्तरं श्रद्धा आचमनीयं समर्पयामि अथ नैवेद्यम्
देवस्य प्रथमे अश्विनार्बाहुभ्याम् ओष्णास्ताभ्याम् देवस्य प्रथमे अश्विनार्बाहुभ्याम् ओष्णास्ताभ्याम् उत्तरावयमं यस्तपक्षायामि मदपक्षायामि केरुता आगमनीयोर्मर्पयामि अन्ताम्बुलं समर्पयामि भोगे भलेश्वर कोरे नागवल्लीतलेरो मुक्ताचूर्णोदरायुक्तो ताम्बूलं प्रतिगच्छतां ताम्बूलं प्रगण्डुर्राजमणीयो समर्पयामि अथ आनन्दमङ्गलकर्पूराणि राजं सन्दर्शयामि जय भोलो सुदर्शन भगवान की जय। अनया ध्यानावाचर जोदारमुदां सुप्रीतहारप्रणामो उत्तरे शुभकर्मण्य विक्रमतो धनानाथामुनस्य सुदेवं विचारणाजानो निम्नश्रवाक्य देवाः निर्माणयर्थात् तपसजो कमस्तोपचाराणिकां समर्पयामि आपः शिवमापस्सन्तु गन्धाः सुगन्धाः पान्तु अक्षताः दृष्ट्यक्षताः पान्तु दर्भाः भक्तिदर्भाः पान्तु पवित्रमस्तु सुपुष्पाणि पुष्पाणि पान्तु सौम्यनस्यमस्तु ॐ भगवानेन स्नेयाम्य स्वरूपस्य प्रवृत्ति स्वभेदरेकरसेनानेनात्मना स्वाकृतभावेन स्वकीयकल्याणसमाप्नो प्रातराराधना सायमाराधना अखिलपरिजनपरिच्छदानुस्वात्मानं स्वयमेव प्रीतं कारयितुमुपक्रमदेव भगवतो वरेण भगवतो वीर्येण भगवतस्तेषां भगवतः कर्मणां भगवतः कर्म करिष्यामि वो भगवान् पवित्रं मम वासुदेव पवित्रं मम तत्पादो पवित्रं त्वं तत्पादोदको पवित्रं ओं तत्पुण्याहं भवन्तु भवन्तु पुण्याहं कर्मणास्तु पुण्याहमस्तु ओं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओं सर्वे सर्वज्ञ सर्वेश्वर सर्वदर्शी समृद्धिर्वशे स्वात्मा हमाराह्यन्योन्याजनन्तः वीरदरतरैक्रोधः निर्दोषानिर्वश्च भगवान् दीर्घायुस्तु दीर्घायुः भगवान् वासुदेवः करोति शिवं मानीयमस्तु शिवं मानीय भगवान् वासुदेवः करोति अक्षरे रक्षन्दास्तु अक्षरमरोकृष्ण भगवान् दीर्घायुषु दीर्घायुष भगवान् वासुदेवः करोति मनसः सौम्यनस्यमस्तु सौम्यनस्य भगवान् वासुदेवः करोति एवं भगवान् वासुदेव शङ्करन्न प्रद्युम्न अनिरुद्ध पुरुषसत्याक्षुतानन्द भगवान् वर्धतां प्रियतां शान्तिरस्तु श्रुतयस्तु भगवदेव वासुदेवास्तु श्रुतय शङ्करजन श्रुतयस्तु प्रद्युम्नश्चाश्रुतय अनिरुद्धकेशवश्च श्रीमन्नारायण सदा माधव श्रुतयेतास्तु गोविन्दश्रुतये तदा स्वन्यस्तु जीवन्तास्तु जीवन्तास्तु मनः प्रणाभिक्रमजन्तास्तु दीर्घमायुष्यमं पुनः समाहितमनश्चास्तु पुण्यां सर्वशक्तिकृतो शङ्खचक्रगदात्मा सर्वेश्वरेश्वरः प्रियतां वासुदेवयं श्रीमति सर्वसिद्धितः प्रियतां प्रियतामद्या गुरुवाक्य सर्वदेवता इतमेकाय प्रवर्त पुण्याहं दीक्षोत्मय वासयित्वा कृष्णमात्मानं प्रोक्षयेत् पुराः इति वादयित्वा इति तिरुकल्याणमहोत्सवाङ्गत्वेन कर्मणः पुण्याहं भवन्तु पुण्याहं कर्मणास्तु पुण्याहं कर्मणास्तु पुण्याहं कर्मणास्तु अवाम्यत् पुण्यं नक्षत्रं तद्भद्रवेदावैषो यथा मे सूर्यपदैति अथ नक्षत्रं नैति यावत्तर्सूर्यो गच्छेत् यद्गण्यं पश्येत् तावत् कृपीदेत् कार्ये स्यात् पुण्याः एव कुरुते तिरुकल्याणमहोत्सवाराधकर्मणः वृत्तिं भवन्तः भवन्तु कर्मणे स्वस्ति कर्मणे स्वस्ति कर्मणे स्वस्ति
ఓనస్తినేంద్ర వద్దస్తవాః తస్తిన కోశా విశ్వవేదామస్య సాక్షివాశ్రమేవస్తినా బృహస్పతిర్దధాతు తిరుకళ్యాణ మహోత్సవారాధన కర్మణః రుచిం భవంతు కర్మర్జితాం కర్మర్ధ్యతాం ఓమధ్యాత్మహవ్యే నమదో వదద్యా మిత్రం దేవం మిత్రదేన్నాస్తు అనురాధాన విషవర్ధయంతః సంజీవేమశరసవీరాः ఓం హిరణ్యవర్ణాశయ పావకాయాసు జాతకశ్యపోయాస్మిన్రః దివ్యా గర్భందరేభ్యో వాస్తానా పశ్యకస్యో నామందో యా భాగం రాజవరుణాయ జమధ్య సజ్జాన దేవ పశ్యజనానాం మదశ్చుతిరజయ పావకాయా या प्रवेमय दोनन शुक्रास्ताना पश्यकस्यो नामवन्दो शिवे नमाचिक्षा पश्यता पश्ययादनो वर्षतदम्ये सर्वागमग्ने गुणस्मितो हवे वामै वत्स्य परमो जयत्वा ओम मानस्वर्जनः अविद्रेण जनिः यः पादा समनागमा प्रणन्तमा देवजनाः प्रणन्तमनवादिया प्रणन्त विश्वायवः जातवेद पवित्रवद पवित्रेण पुनाहिमा शुक्रेण देवदैत्यत अग्नेः कर्ता कृतो गमन यत्ते पवित्रमर्तिषे ओम महेश्वरेवि प्रतिदेव्यागाद यस्वैस्तने भवोरितवृष्टाः येन देवा पवित्रेण आत्मानं पठते सदा तेदास्तधारेण पावमान्यः प्रणन्तमा राजावत्तिं पवित्रो ततोऽत्यामकं जन्मयो जयन ब्रह्मविदावय इन्द्रस्वनेति सहमापणात् सोमस्वस्यावरुणसमेस्याः यवो राजाः पर्वणाविप्रातुमा जातवेदामोर्जयन्त्यापणात् वान्दत्संयो रावणेमहे गातो यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्वनः तस्तिर्मानुषेभ्यः ऊर्ध्वन्दिगातुमेघज शन्नो अर्धद्विपदये शञ्चतुष्पदये ॐ शान्तिः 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 ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवामहे तेजस्विनावधीतमस्तमा विद्विषावहे ॐ शान्तिः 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 साधकस्तादर्भाणि गृहीत्वा तान् करगोपर्विन्यस्य साक्षात् करकजलमर्घ्यमार्घ्यपात्रे सिञ्चन् ओम अदशान्तिरस्तु तुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आज्ञायामि प्रणतप्रतिहतमस्तु सर्वं परमस्तु सर्वशोभनमस्तु दिनदिने आलयाभिवृद्धिरस्तु वंशाभिवृद्धिरस्तु गोत्राभिवृद्धिरस्तु ऐशान्यामहिर्देशान्नदिनास्तु आज्ञायामि प्रणतप्रतिहतमस्तु सर्वसम्पदमस्तु सर्वशोभनमस्तु अर्घ्यजलोकरगोहतकेन संयोज्य ओम शरदारकं सहस्रदारमवलीदारमच्चित्रमनन्दमक्षेमरं भगवान् वासुदेवः पुनादो तानानि देशानि सहस्रबाहुवरेण्यनामानि नामा तेभ्यो नमस्ते मधुसूदनाय तत्राभिमानोपरिरक्षयन्तौ ओम प्राच्यां शिवासुदेवो माध्येतात् दक्षिणस्यां निसङ्गस्यो माध्येतात् प्रतीच्यां शिवद्युम्नो माध्येतात् उदीच्यां शरणो माध्येतात् ऊर्ध्वायां शेदादरो महापुरुषो श्रीमन्नारायणो माध्येतात् इत्येतेभ्यः श्रीवैष्णवेभ्यः नानानामेभ्यः नानागोत्रेभ्यः श्रीवासुदेव पुण्याः वाचजलेन आलयाय सम्मानादीं प्रोक्षयेत् ब्रह्मराष्ट्रारहं पठो ओम वायुष्टामयो भवस्तानो महेरणाय दक्षशिवतमस्तस्य भादे देहनः शरीरव मातरः अस्मारङ्गममो यस्य क्षयाय जन्मता आपो जनयद्भाचनः పుణ్యాహవచన కార్యక్రమం చేసుకున్నాం అన్నమాట. ఈ యొక్క విశ్వక్సేన ఆరాధన పుణ్యాహవచన కార్యక్రమం ఎందుకు చేసుకుంటామంటే ఆ యొక్క విశ్వక్సేన ఆరాధన శ్రీ మహావిష్ణువుకి ఉన్నటువంటి సైన్యానికి చండప్రచండ భద్రసభద్ర జయ విజయ భాత్ విధాతృ ద్వార
वचक्षुराज नमः तस्य प्रादाय मन्यवो जाग्रवायुमस्तमिन्नदे विष्णोर्यः परमोपनो
मांगल्यवदन्तु नानेना लोकरक्षण हेतुना कंठे बध्नामि शुभगे त्रैलोक्यो मंगलं कुरु मांगल्यवदन्तु नानेना लोकरक्षण हेतुना कंठे बध्नामि शुभगे त्रैलोक्यो मंगलं कुरु मांगल्यधारणमोऽस्तु शुभमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु मांगल्यवदन्तु नानेना ओम प्रजापतिस्त्रियामिषः मुष्कयोर्दधान्तमोः कामस्य तृप्तिमानन्दो यतोऽस्यामगो हिरण्मयोः तेन ब्रह्मविदो भयो इन्द्रस्तु नेतेनहमापुनादो सोमस्वस्य वरुणस्वमेत्स्याः यमो राजाः प्रभुणाभिः पुनातु मा जातवेदा मूर्धयन्त्या पुनातु స్వామివారికి డైరెక్ట్ పోయకూడదు అనేక పాదాలకు పోయింది ఓం ప్రజాపతి స్త్రియామిషః ముష్కయోర్ అందరూ చెప్పండి Hallelujah.